श्रीगुरुभ्यो नमः। यदप्युक्तं मन्त्रार्थवादयोः अन्यार्थत्वान्न देवताविग्रहादिप्रकाशनसामर्थ्यमिति अयं मुख्यः प्रश्नः। एतत् सर्वमस्तु मन्त्रार्थवादयोः अन्यार्थत्वं खलु। तर्हि देवताविग्रहादिप्रकाशनसामर्थ्यं कथं? मन्त्रार्थवादाः यदर्थाः तत्प्रकाशनसामर्थ्यं खलु तेषां भवति। देवताप्रकाशनसामर्थ्यं कथम् इति अत्र ब्रूमः। प्रत्ययौ हि सद्भाव असद्भावयोः कारणं न अन्यार्थत्वम् अनन्यार्थत्वं वा? प्रत्ययौ हि सद्भाव असद्भावयोः कारणं मन्त्रार्थवादेभ्यः देवताविग्रहादि प्रत्ययः अस्ति। देवताविग्रहादि प्रत्ययः अस्ति वा? अस्ति इति वक्तव्यम्। अस्ति चेत् तस्य सद्भावः निश्चेतव्यः। यदि न मन्त्रार्थवादेभ्यो देवताप्रत्ययो नास्ति चेत् तस्य सद्भावः मास्तु। एवञ्च देवताविग्रहादिकं प्रतीयते न वा इति परीक्ष्यताम् प्रथमतः। एतावता समाप्यते इति न, क्रमेण कोटयः भवन्ति। मन्त्रार्थवादयोः अन्यार्थत्वं भवतु, अन्यार्थत्वं वा अनन्यार्थत्वं वा इति अन्यदेतत्। तेभ्यः देवताविग्रहादयः प्रतीयन्ते वा न वा? यथा श्रुते प्रतीयन्ते एव। प्रतीयमानं तत् किमर्थं त्यज्यते? मानान्तरविरोधात् इत्यादि वक्तव्यं भवता। मानान्तरविरोधादिकं नास्ति यत्र तत्रापि किमर्थं त्यज्यते? वाक्यात् प्रतीयते खलु इति नैव इति वक्तव्यम्। अनपेक्षितत्वात् इत्युक्ते अपेक्षां दर्शयिष्यामः। तथा ह्यन्यार्थमपि प्रस्थितः पथि पतितं तृणपर्णाद्यस्ति इत्येव प्रतिपद्यते। एकम् उदाहरणं दीयते लोके। अन्यार्थमपि प्रस्थितः, ग्रामं गन्तुं प्रस्थितः, ग्रामदर्शनाय एव सः प्रस्थितवान् अस्ति। मध्ये मार्गं तृणादिकं यदा दृश्यते अस्ति इत्येव प्रतिपद्यते खलु। एवमेव अर्थवादस्तु विधेयस्तुत्यर्थं प्रवृत्तः। तथापि द्वारतया देवताविग्रहादिकं यदा वदति तदा देवताविग्रहादिकम् अर्थवादेभ्यः प्रतीयमानम् अस्ति इत्येव प्रतिपद्यते इति। अत्राह विषम उपन्यासः। अत्र पूर्वपक्षीयाः विषमः उपन्यासः। दृष्टान्तः विषमः इत्यर्थः। भवता उक्तः दृष्टान्तो विषमः। तत्र हि तृणपर्णादिविषयं प्रत्यक्षं प्रवृत्तमस्ति येन तदस्तित्वं प्रतिपद्यते। अत्र किं वैलक्षण्यं नाम, ग्रामं गन्तुं प्रवृत्तः सः पुरुषः। ग्रामं गन्तुं प्रवृत्तेन पुरुषेण तस्य गमनं किमर्थम् इति पृष्टे ग्रामसंयोगाय इति वक्तव्यं। मार्गे पतितं तृणपर्णादिकम् अस्ति इत्येव तेन प्रतिपद्यते इत्यस्य कारणं किं? मार्गे पतितं तृणपर्णादिकं ग्रहीतुं तस्य इन्द्रियं सन्निकृष्टं वर्तते। एवञ्च इन्द्रियरूपेण प्रमाणेन मार्गे सन्निकृष्टं मार्गे विद्यमानं तृणपर्णादिकम् अस्ति इति सः निश्चिनोति। तन्निश्चयाय सः प्रस्थितः नास्ति, ग्रामं गन्तुं प्रस्थितः। एतावता किं जातं? प्रमाणं विना किञ्चित् प्रतिपन्नं वा तेन? मार्गे विद्यमानं तृणपर्णादिकम् अस्ति इति तेन प्रतिपन्नं चेत् प्रमाणसत्वात् तत्र प्रमाणं वर्तते तस्य। प्रकृते किं वैषम्यम् इत्युक्ते मन्त्रार्थवादादिकं तु शब्दरूपं प्रमाणं। शब्दरूपं प्रमाणं किमर्थं प्रवृत्तम् इति पृष्टे द्वयार्थम् इति वक्तुं न शक्यते। अनेनैव शब्दरूपेण प्रमाणेन विधेः प्राशस्तिरूपः, विधेयस्य प्राशस्तिरूपोऽप्यर्थः समर्पणीयः। मध्ये देवताविग्रहादिकं च समर्पणीयम् इत्युक्ते शब्दस्य व्यापारद्वयं, शब्दरूपस्य एकस्य प्रमाणस्य व्यापारद्वयं कल्पनीयं स्यात्। भवता प्रदर्शिते दृष्टान्ते तथा नास्ति। तृणपर्णादिकं मार्गे पतितं वर्तते इति एतद्ग्राहकं प्रमाणं प्रत्यक्षादिकं। ग्रामप्राप्त्यर्थं साधनम् अन्यत्, तत् प्रत्यक्षप्रमाणं न। तस्य उद्देश्यभूता ग्रामप्राप्तिः प्रत्यक्षप्रमाणेन सिद्ध्यति इति न, तत् गमनेन सिद्ध्यति। तृणपर्णादिकं तु प्रत्यक्षप्रमाणेन सिद्ध्यति। तद्वदिदं न। अत्र वाक्यरूपं प्रमाणमेव अंशद्वयं ग्राहयति इति वक्तव्यम्।
इत्युक्ते वाक्यस्य उभयत्र तात्पर्यं कल्पनीयमिति वाक्यभेदः एव भविष्यति। नाम इन्द्रियं यत्र यत्र व्यापारः अस्ति तमेव अर्थं बोधयति। तद्वदेव शब्दस्य इदानीं कुत्र व्यापारः अस्ति इति कल्पनीयम्। एकत्र व्यापारः निश्चितः तर्हि तावत् इन्द्रियस्य किं जातम्, इन्द्रियस्य अनेकैः सन्निकर्षैः अनेकबोधने सामर्थ्यमस्ति। एवं शब्दस्य तथा न शब्दस्य नास्ति। शब्दस्तु एकेन व्यापारेण एकं बोधयति। तत् कः व्यापारः इति भवता निश्चीयतां तावदेव। एकेन व्यापारेण एकं बोधयति, मध्ये अन्येन व्यापारेण अन्यत् बोधयति इति तु शब्दस्य सामर्थ्यं तथा नास्ति। इदं वैलक्षण्यं द्रष्टव्यं खलु इति उच्यते। अत्र आह विषमः उपन्यासः। तत्र हि तृणपर्णादिविषयं प्रत्यक्षं प्रवृत्तमस्ति येन तदस्तित्वं प्रतिपद्यते। अत्र पुनर्विद्युद्देशैकवाक्यभावेन स्तुत्यर्थे अर्थवादे न पार्थगर्थ्येन वृत्तान्तविषया प्रवृत्तिः शक्या अध्यवसातुम् अत्र सम्यक् अस्ति प्रयोगः। अत्र विद्युद्देशो नाम विधिवाक्यम् इत्यर्थः। विद्युद्देशः इत्यस्य विधिवाक्यम् इत्यर्थः। विद्युद्देश एकवाक्यभावेन विद्युद्देशेन सह एकवाक्यत्वमस्ति अर्थवादस्य। पदैकवाक्यता अस्ति। विद्युद्देश एकवाक्यभावेन स्तुत्यर्थे अर्थवादे, अर्थवादः स्तुत्यर्थः विधिवाक्येन एकवाक्यतां प्राप्य विद्युद्देश एकवाक्यत्वम् इत्युक्ते विधिना सह एकवाक्यत्वम् इत्यर्थः। तावदेव विधिना एकवाक्यतां प्राप्य विधेयस्तुतिं कुर्वन् अर्थवादः तस्य न पार्थगर्थ्येन वृत्तान्तविषया प्रवृत्तिः। वृत्तान्तो नाम अवान्तरवृत्तान्तः, देवताविग्रहादिवृत्तान्तः। तद्विषया वृत्तान्तविषया प्रवृत्तिः नैव अध्यवसातुं शक्यते। अध्यवसातुं शक्यते, पार्थगर्थ्येन अध्यवसातुं न शक्यते। इत्युक्ते देवताविग्रहादिकञ्च तात्पर्येण बोधयति, विधेयप्राशस्त्यञ्च तात्पर्येण बोधयति इत्येवं वक्तुं न शक्यते। किं तर्हि वक्तव्यं? देवताविग्रहादिप्रदर्शनद्वारा विधेयतात्पर्यं बोधयति। तर्हि देवतादिविग्रहादिप्रदर्शनमपि किमर्थं? विग्रहप्रदर्शनार्थं न। इदानीम् उदाहरणार्थं वज्रहस्तपुरन्दरः इति एकं वाक्यं स्वीकुर्मः। वज्रहस्तपुरन्दरः, पुरन्दरः इन्द्रः। इन्द्रः कीदृशो वर्तते? वज्रहस्तो वर्तते इति अर्थवादेन उक्तम्। अयम् अर्थवादः किं कुर्यात्? इन्द्रदेवताकस्य कर्मणः प्राशस्त्यं बोधयेत्। इन्द्रदेवतायाः वज्रहस्तत्वम् उक्त्वा तद्देवताकस्य कर्मणः प्राशस्त्यं बोधयिष्यति इति वक्तव्यं। तदर्थं प्रवृत्तेन अनेन अर्थवादवाक्येन इन्द्रस्य वज्रहस्तत्वं तात्पर्येण प्रतिपाद्यते इति वक्तुं न शक्यते। किन्तु इन्द्रस्य वज्रहस्तत्व कथनद्वारा इन्द्रदेवता उत्कृष्टा इति प्रतिपादनद्वारा तद्देवताकं कर्म उत्कृष्टम् इति प्रतिपादयति। तत्र प्रवृत्तिविशेषं सम्पादयति इत्येव स्थितम्। अतः स्वातन्त्र्येण इन्द्रदेवतायाः वज्रहस्तत्वप्रतिपादने इति सिद्धान्ते तथा वक्तव्यं। तद् वक्तुं न शक्यते इति पूर्वपक्षः। पूर्वपक्षी खलु पृच्छति, पूर्वपक्षी पृच्छति इदम्। सिद्धान्तिना किं वक्तव्यम्? इन्द्रस्य वज्रहस्तत्वप्रतिपादनद्वारा देवतायाः शरीरं वर्तते इति वक्तव्यम् इति। नाम स्तुत्यर्थं यः द्वारीभूतबोधः अपेक्षते तत्रैव देवताविषयः इति वक्तव्यम्। देवतायाः विग्रहः विषयः, देवताविग्रहः क्वचित् यत्र अस्ति तत्र। एवं न शक्यते खलु इति पूर्वपक्षिणां प्रश्नः। अत्र पुनर्विद्युद्देशैकवाक्यभावेन स्तुत्यर्थे अर्थवादे न पार्थगर्थ्येन वृत्तान्तविषया प्रवृत्तिः शक्या अध्यवसातुं। भवता प्रदर्शिते दृष्टान्ते तु पार्थगर्थ्येन प्रत्यक्षप्रमाणस्य प्रवृत्तिरस्ति तृणपर्णादिग्रहणाय। तस्मात् तत्र सः अस्ति इति निश्चयो भवति। अत्र तथा नास्ति। एकं प्रमाणं प्रत्यक्षप्रमाणम् अन्यार्थेन यदर्थेन प्रवृत्तं तद्विषयमेव प्रत्यक्षं जनयति। अतः दृष्टान्तो विषमः। न हि महावाक्ये अर्थप्रत्यायके अवान्तरवाक्यस्य पृथक् प्रत्यायकत्वमस्ति। महावाक्यं यदा किञ्चित् अर्थप्रत्यायकं तत्र तत् अवान्तरवाक्यस्य
स्वातन्त्र्येण किञ्चिदर्थप्रत्यायकत्वं नास्ति अस्ति चेत् महान् दोषः स्यात् अत्र खलु पदैकवाक्यता वक्तव्या अर्थवादानां विधिवाक्येन सह पदैकवाक्यता इति खलु उच्यते पदैकवाक्यतास्थले महावाक्यार्थापेक्षया अवान्तरवाक्ययोजना नेष्यते पदैकवाक्यता नाम का तत् पदत्वेन एकमर्थम् उपस्थापयति यथा न एकार्थोपस्थापकत्वम् अनेकेषां पदानाम् एकमुख्यविशेष्यक अर्थोपस्थापकत्वम् अनेकेषां पदानाम् इयं पदैकवाक्यता पदैकवाक्यतास्थले इदानीम् अर्थवादस्तु यद्यपि वाक्यं परन्तु पदार्थमेव समर्पयति प्राशस्त्यम् इति कृत्वा पदैकवाक्यता वक्तव्या विधिना सह पदस्थानीयं तद् पदार्थोपस्थापनमेव करोति तथा च पदैकवाक्यता वक्तव्या पदैकवाक्यतास्थले अवश्यं महावाक्यार्थद्वारभूते अर्थे पृथक् तात्पर्यं नेष्यते यदि उच्येत तर्हि महान् विप्लवो भवति यथा न हि महावाक्यार्थप्रत्यायके अवान्तरवाक्यस्य पृथक् प्रत्यायकत्वमस्ति यथा न सुरां पिबेत् इति नञ्वति वाक्ये पदत्रयसम्बन्धात् सुरापानप्रतिषेधः एव एकः अर्थः अवगम्यते न पुनः सुरां पिबेदिति पदद्वयसम्बन्धात् सुरापानविधिरपि एवं लभ्यते वा न सुरां पिबेत् इत्यस्य वाक्यस्य अर्थद्वयं सुरापानप्रतिषेधः सुरापानविधिश्च इति नास्ति सुरां पिबेत् इति नञं परित्यज्य सुरां पिबेत् इति एकः वाक्यार्थबोधः न सुरां पिबेत् इति अपरो वाक्यार्थबोधः इति यथा न शक्यते अतः यत्र पदैकवाक्यत्वम् एकार्थमुख्यविशेष्यकबोधजनकत्वं तत्र वक्तव्यम् इति अत्रोच्यते अतः प्रकृते किमर्थं तस्मात् अर्थवादवाक्यानाम् एकार्थोपस्थापकत्वमेव स्तुतिरूपार्थोपस्थापकत्वमेव एवम् अन्यार्थोपस्थापकत्वं नास्ति यः अर्थः महावाक्यस्य महावाक्यघटकतया अपेक्षते स एव अर्थः उपस्थाप्यते महावाक्यघटकतया यः अपेक्षते इत्युक्ते विध्यन्वयी यः अर्थः अर्थवादेन समर्प्यते स एव अर्थः अन्यत् सर्वं प्रतीतिमात्रं न तत्र विवक्षा अत्रोच्यते विषमः उपन्यासः तवापि उपन्यासः विषम एव न सुरां पिबेत् इति स्थलम् उदाहृत्य त्वया यदुक्तं तदपि विषममेव युक्तं यत् सुरापानप्रतिषेधे पदान्वयस्य एकत्वात् अवान्तरवाक्यार्थस्य अग्रहणं अर्थवादयोस्तु अर्थवादस्थानि पदानि पृथगन्वयं वृत्तान्तविषयं प्रतिपाद्य अनन्तरं कैमर्थ्यवशेन कामं विधेस्तावकत्वं प्रतिपद्यन्ते स्थावकत्वं प्रतिपद्यन्ते अत्र किमुक्तं ज्ञायते वा इदमेव स्थलम् इदानीं सिद्धान्तप्रतिपादकम् अर्थवादवाक्यानां विधिना सह पदैकवाक्यता नेष्यते इदमेव उक्तम् इदानीं वाक्यैकवाक्यता वक्तव्या न तु पदैकवाक्यता पदैकवाक्यता स्थले भवता प्रदर्शितं सम्यक् तदेव विषमः उपन्यासः इत्युक्तं युक्तं यत् सुरापानप्रतिषेधे पदान्वयस्य एकत्वात् अवान्तरवाक्यार्थस्य अग्रहणं पदान्वयः अत्र एकः अत्र अन्वयद्वयं नास्ति सुरां पिबेत् इत्येकः अन्वयः न सुरां पिबेत् इत्यपरः अन्वयः इति नास्ति यतः न सुरां पिबेत् इति वाक्यात् एक एव वाक्यार्थबोधो जायते एकार्थमुख्यविशेष्यकः एक एव बोधो जायते तस्माद् वाक्यादिति कृत्वा अत्र अन्वयशब्दः सामान्यतः यथा काव्यादिषु प्रयुज्यते तथा प्रयुज्यते वा उत सम्बन्धार्थकत्वेन उच्यते वा वाक्यार्थसम्बन्धः अन्वयः अन्वयः नाम स एव खलु पदार्थसम्बन्धः अन्वयः पदार्थद्वारा पदयोरपि अन्वयः अस्ति युक्तं यत् सुरापानप्रतिषेधे पदान्वयस्य पदानां परस्परान्वयस्य परस्परसम्बन्धस्य आकाङ्क्षादेः एकत्वात् अवान्तरवाक्यार्थस्य अग्रहणं सुरां पिबेत् इति अपरो वाक्यार्थः ततः न स्वीक्रियते अत्र तु विद्युद्देशार्थवादयोस्तु विद्युद्देशः विधिवाक्यम् अर्थवादः तत् सन्निधौ पठितः वाक्यशेषः विद्युद्देश अर्थवादयोस्तु अर्थवादस्थानि पदानि पृथगन्वयं वृत्तान्तविषयं प्रतिपद्य अस्य अर्थकः अर्थवादवाक्यं प्रथमतः स्वातन्त्र्येण एकं वाक्यार्थबोधम् जनयित्वा
कैमर्थ्यवशेन वज्रहस्तपुरन्दरः इति अस्ति वज्रहस्तपुरन्दरः इति वाक्यात् वज्रहस्तत्वादिरूपविशिष्टः इन्द्रः एवं पुरन्दरः अयमर्थः किमर्थम् अयमर्थः कश्चन प्रतिपादितः तद्विषयकः एकः अन्वयः प्रतीयते अनन्तरं का आकाङ्क्षा भवति किमर्थमिदमुक्तम् इति कैमर्थ्यवशेन कामं विधेयस्तावकत्वं प्रतिपद्यते अस्तु नाम कामं नाम अस्तु विधेयः स्थावकत्वं विधेयः स्थावकत्वं नाम विधेयस्य इत्यर्थः विधिः विधेयः विधेयस्य स्थावकत्वं प्रतिपद्यन्ते इत्यस्तु यथा हि परन्तु इदानीं गौरवलक्षणो वाक्यभेदः भवति व्यापारद्वयं कल्पनीयम् एकस्यैव शब्दस्य वाक्यस्य प्रतीयते खलु वाक्यार्थः अवान्तरः वाक्यार्थबोधः न प्रतीयते वा तद् सर्वैरपि कल्पनीयम् अवान्तरतात्पर्यकल्पने गौरवं भवति इति तु सत्यं परन्तु सः अपेक्षितः अर्थश्चेत् सः तद् गौरवं दोषाय नास्ति अनेन वाक्येन जननीया प्रमा तत्र लक्षणया क्रियमाणा एव इति पूर्वपक्षिणा निर्णेतुं शक्यते खलु किं का जननीया प्रमा नाम अर्थवादवाक्यं श्रुत्वा कश्चन बोधः प्रतीयते परन्तु सः न प्रमात्मकः अत्र प्रमात्मकस्तु स्तुतिविषयकः बोधः एव प्रमात्मकः इत्यपि न इति पूर्वपक्षिणा वा पूर्वपक्षिणा तथा उच्यते एवम् उच्यते खलु उच्यते तर्हि व्यापारद्वयं प्रमाजननार्थं व्यापारद्वयं तत्र न कल्प्यते अस्मन्मते तु कल्प्यते न कल्प्यते तर्हि गौरवलक्षणो वाक्यभेदः अस्ति अस्तु इष्यते इत्येव अपेक्षते सः गौरवलक्षणो वाक्यभेदो नाम महान् दोषो न सः विद्यावृत्तिलक्षणवाक्यभेदवत् अयं दोषो न गौरवं तु इष्यते यतः गौरवं नाम किं गौरवं फलमुखं गौरवं तत् तस्य उपयोगः अस्ति इति यदा निर्णीयते तदा फलमुखं गौरवम् अवान्तरतात्पर्यकल्पने वस्तुगत्या अवान्तरतात्पर्यमपि कल्पनीयमिति अत्र नोक्तं प्रतीतिमात्रेण स्वीक्रियते इत्युक्तं यथा हि वायव्यं श्वेतमालभेदभूतिकामः इत्यत्र विद्युद्देशवर्तिनां वायव्यादिपदानां विधिना सम्बन्धः नैवं वायुर्वै क्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भूतिं गमयति इत्येषाम् अर्थवादगतानां पदानां किमुक्तं वायव्यं श्वेतमालभेदभूतिकामः इत्यत्र विद्युद्देशवर्तिनां विधिवाक्यवर्तिनां वायव्यादिपदानां विधिना सम्बन्धः अस्ति पदैकवाक्यता अस्ति वायव्यं श्वेतम् आलभेत भूतिकामः इति विधिवाक्यं खलु तद्घटकानां पदानां तत्र पदैकवाक्यता अस्ति एवं वायुर्वै क्षेपिष्ठा इति यः अर्थवादः तत् सन्निधौ श्रुतः तस्य पदैकवाक्यता अस्ति वा इत्युक्ते नास्ति यतः पदानामेव तत्र साक्षात् वायव्यम् इत्यनेन अन्वयः न प्रतीयते अर्थवादवाक्यघटकानां पदानां पृथगेव एकं वाक्यार्थबोधं जनयितुं सामर्थ्यं प्रतीयते न हि भवति वायुर्वा आलभेत क्षेपिष्ठा देव न हि वायुर्वा आलभेत क्षेपिष्ठा देवता वा आलभेत एवमस्ति वा एवं प्रतीयते वा वायव्यम् आलभेत श्वेतम् आलभेत भूतिकामः आलभेत इतिवत् क्षेपिष्ठा आलभेत देवता आलभेत एवं प्रतीयते वा क्रियान्वयो नास्ति साक्षात् नास्ति इति एवञ्च पदैकवाक्यता नास्ति इति स्पष्टं प्रतिपाद्यते तदर्थम् अर्थादस्य वायुस्वभावसङ्कीर्तनेन तु अवान्तरमन्वयं प्रतिपद्य एवं विशिष्टदैवत्यमिदं कर्म इति विधिं स्तुवन्ति एवं विशिष्टदैवत्यमिदं कर्म एवं विशिष्टदैवत्यम् एवं विशिष्टदेवताकम् एवं गुणकदेवताकम् इदं कर्म मीमांसकाः अपि एवं पदैकवाक्यतां न वदन्ति तेपि किं वदन्ति अन्ततो गत्वा प्राशस्त्यरूपं पदार्थम् उपस्थापयति अर्थवादवाक्यम् अर्थवादवाक्यानां सर्वेषां पदत्वं प्रकल्प्यते नाम पदत्वं प्रकल्प्य एकं पदम् इति तदेव पदत्वं प्रकल्प्य इत्यस्य पदार्थोपस्थापकत्वात् पदत्वं प्रकल्प्य एकपदोपस्थापकत्वात् एकं पदम् अर्थवादवाक्यं स्वरूपेण वाक्यम् इति प्रतीयते स्वरूपेण तद् वाक्यमेव तथापि तस्य वाक्यस्थानीयत्वं नास्ति किन्तु पदस्थानीयत्वमेव इति कृत्वा गौणं पदत्वं
गौणं पदत्वं तदर्थवादवाक्यस्य पदत्वं गौणमेव इति कृत्वा पदार्थोपस्थापकत्वम् आलोच्य पदैकवाक्यतां वदन्ति एतादृशपदैकवाक्यता कथनं स्वारसिकं नास्ति इत्येव इदानीम् उच्यते मुख्यं पदत्वं न स्वारस्यं मुख्यपदैकवाक्यता इयं न गौणीपदैकवाक्यता भवता उच्यते अस्माकं वादः किमर्थं गौणीपदैकवाक्यता उच्यते वाक्यैकवाक्यता एव उच्यताम् एवं यत्नेन पदैकवाक्यता वक्तव्या इति किमर्थम् एवम् इति आशयः अस्माकं वाक्यैकवाक्यत्वे सति स्वातन्त्र्येण यः अर्थः प्रतीयते सः तदा अपेक्षते इदानीं किं जातं वाक्यैकवाक्यता यदा व्यवस्थाप्यते तदा अर्थवादवाक्यात् कश्चित् अर्थः विध्यन्वयात् प्राक् निराकाङ्क्षः कश्चन अर्थः उपस्थापितः निराकाङ्क्षः इत्यस्य अर्थः कः अन्वयोपयोगिनी आकाङ्क्षा न शान्ता आकाङ्क्षा नास्ति नावशिष्यते शान्ता अयं विषयः किमर्थम् उक्तः इयम् आकाङ्क्षा तत्र शाब्दबोध उपैका आकाङ्क्षा न अवगतं वा शाब्दबोध उपैका आकाङ्क्षा न इयं शाब्दबोधस्तु जातः किम् उक्तम् इति नावगतं वा अवगतम् एकैकस्य वाक्यस्य वाक्यार्थ उपैका आकाङ्क्षा शान्ता सा शान्ता पुनः इदं किमर्थं प्रतिपाद्यते इति वाक्यार्थ उपैका आकाङ्क्षा नाम क्रियाकारकयोः परस्परान्वय आकाङ्क्षा सा तु शान्ता वज्रहस्तः पुरन्दरः इन्द्रः वज्रहस्तः वर्तते सम्यक् वाक्यार्थबोधो जातः इदं वाक्यं किमर्थम् इति तु इयम् आकाङ्क्षा वाक्यार्थ पर्यवसायनोपयोगिनी नास्ति सा प्रयोजनविषयिणी आकाङ्क्षा तदर्थम् एकवाक्यता कल्प्यतां पुनः अतः वाक्यैकवाक्यता एव युक्ता न हि भवति वायुर्वा आलभेत क्षेपिष्ठा देवता वा आलभेत इत्यादि वायुस्वभावसङ्ख्या यदि एवमस्ति तर्हि सः मुख्यः पदान्वयः एवं मुख्या पदैकवाक्यता भवता उच्यमाना तु गौणीपदैकवाक्यता मीमांसकेन वायुस्वभावसङ्कीर्तनेन तु अवान्तरमन्वयं प्रतिपद्य एवं विशिष्टदैवत्यमिदं कर्म इति विधिं स्तुवन्ति इत्यभिप्रायेण विधिं स्तुवन्ति तद्यत्र सः अवान्तरवाक्यार्थः प्रमाणान्तरगोचरः भवति तत्र तदनुवादेन अर्थवादः प्रवर्तते इदानीम् अर्थवादत्रैविध्यमुच्यते यः अर्थवादेन प्रतिपादितः वाक्यार्थः यः अस्ति सः प्रमाणान्तरेणापि प्रतिपन्नश्चेत् सः अर्थवादः अनुवादः इति उच्यते अनुवादः अग्निर्हिमस्य भेषजम् अयम् अनुवादः प्रमाणान्तरप्रतिपन्नः अर्थः यदा उच्यते सः अनुवादः अत्र तदनुवादेन अर्थवादः प्रवर्तते तदनुवादपूर्वकम् अर्थवादः प्रवर्तते इति कृत्वा सः अर्थवादः अनुवादः इति उच्यते तदनुवादः नाम प्रमाणान्तरसिद्ध अर्थानुवादेन अर्थवादः प्रवर्तते एवं यत्र प्रमाणान्तरविरुद्धस्तत्र गुणवादेन प्रमाणान्तरविरुद्धः अर्थः यत्र उच्यते यजमानप्रस्तरः इत्यादि सः गुणवादः यत्र तु तदुभयं गुणवादः इति कुतः उच्यते इत्युक्ते गौण्या वृत्त्या तत्र यजमानशब्दस्य कर्तुनिर्वर्तकः इति अबाधितार्थः आनेतव्यः अस्ति अतः गुणवादः गौणार्थबोधकत्वेन विधेयस्तावकाः एवं यत्र तु तदुभयं नास्ति तत्र किं प्रमाणान्तराभावात् गुणवादः स्यादाहोस्वित् प्रमाणान्तर अविरोधात् विद्यमानार्थवादः इति प्रतीतिशरणैर्विद्यमानवादः एव आश्रयणीयः न तु गुणवादः यत्र तु तदुभयं नास्ति मानान्तरप्राप्तिरपि नास्ति मानान्तरेण विरोधोऽपि नास्ति तत्र किं कर्तव्यं विद्यमानार्थवादः सः एवञ्च स्तुत्यर्थम् उच्यते चेत् अविद्यमानमेव भवेत् इति कोऽपि नियमो नास्ति खलु अविद्यमानमपि भवितुमर्हति लोकेपि कस्यचित् महतः स्तुतिं करोति कश्चित् इत्युक्ते अविद्यमानमेव उक्त्वा स्तुतिः कर्तव्या इत्यस्ति वा विद्यमानेनापि धर्मेण नास्ति विद्यमानेनापि धर्मेण स्तुतिः सम्भवति तथा न स्वीकुर्वन्ति विद्यमानमुच्यते चेदपि विद्यमानेन अर्थेन स्तुतिः सम्भवति स्तुतिरेव सर्वत्र नापेक्षते इति एतदर्थम् उक्तम् इत्युक्ते विद्यमानम् अर्थम् उक्त्वा स्तौति इति कृत्वा स्तुतौ तात्पर्यं नास्ति इत्यपि न स्तुतौ तात्पर्यं भवति स्तुतिश्च विद्यमानार्थेन सम्भवति एवं
एवं यत्र तु तदुभयं नास्ति तत्र किं प्रमाणान्तराभावात् गुणवादः स्यादाहोस्मित् प्रमाणान्तर अविरोधात् विद्यमानार्थवादः इति प्रतीतिशरणैः इति स्थिते किं कर्तव्यं प्रतीतिशरणैः प्रतीतिम् प्रतीतिम् अबाधितार्थिकां प्रतीतिं तथैव स्वीकर्तुं प्रवृत्तैः प्रतीतिशरणैः विद्यमानवादः एव आश्रयणीयः न गुणवादः अयं विद्यमानवादः इति यत्र आश्रयितुं शक्यते तत्र गुणवादः न आश्रयणीयः प्रमाणान्तरं नास्ति चेदपि प्रमाणान्तरविरुद्धं नास्ति एवं प्रमाणान्तरविरुद्धं न इन्द्रदेवता वज्रहस्ता वर्तते वज्रः हस्ते यस्य न वज्रहस्ता इति तत्र प्रमाणं नास्ति इन्द्रदेवता तथाविधा नास्ति इति तत्र प्रमाणं वर्तते वा नास्ति तर्हि तथैव स्वीक्रियते एतेन मन्त्रो व्याख्यातः मन्त्रो व्याख्यातो नाम मन्त्रेणापि उच्यमानं मन्त्रोऽपि अन्यार्थः खलु कर्मसम्बन्धी अर्थस्मारणार्थः तथापि अवान्तरवाक्यविधया यदि किञ्चित् मन्त्रेणापि कश्चित् अर्थः प्रतिपाद्यते सोऽपि स्वीक्रियते स्वीकर्तव्य एव अपि च विधिभिरेव इन्द्रादिदैवत्यानि हवींषि इदानीं पदैकवाक्यवाक्ययोः किं वैलक्षण्यमागतम् अस्ति खलु पदैकवाक्यता नाम बोधौपैक अन्वय अपेक्षिणी आकांक्षा आकांक्षया यानि पदानि वाक्यार्थं बोधयन्ति तानि तत्र पदैकवाक्यता अस्ति पदानां वाक्यार्थबोध औपैक आकांक्षावशेन यत्र एकमुख्यविशेष्यक अर्थप्रतिपादकत्वं तत्रैव पदैकवाक्यता इति इदानीम् अर्थवादवाक्यानां वाक्यार्थबोधजननाय प्राशस्त्यलक्षणा नापेक्षते प्राशस्त्यलक्षणा किमर्थम् अपेक्षते प्रयोजनाकांक्षया प्रयोजनाकांक्षा न पर्यवसिता इति कृत्वा प्राशस्त्यलक्षणा आश्रियते इत्येव इतः परम् एकः प्रश्नः उत्तरणीयः अस्ति कः प्रश्नः अस्तु अर्थवादवाक्येन प्रतिपाद्यमानः अर्थः साक्षात् प्रतिपाद्यमानः अर्थः मानान्तरेण अबाधितः मानान्तरेण अनधिगतश्चेत् सः स्वीक्रियते इत्युक्तं तात्पर्यम् अप्रकल्प्यापि अवान्तरतात्पर्यं प्रकल्प्य इति विवरणकाराणाम् आशयः भामतीकारास्तु अवान्तरतात्पर्यम् अप्रकल्प्यैव इत्युक्तम् अवान्तरतात्पर्यप्रकल्पनमपि नापेक्षते भाष्ये तथैव प्रतीयते अवान्तरतात्पर्यम् इति शब्दोऽपि नास्ति भाष्ये मानान्तरेण न प्राप्तं न च विरुद्धं तर्हि तत् स्वीक्रियते इत्युक्तम् अपेक्षावशात् इति वक्तव्यं खलु अपेक्षा नास्ति चेत् किमर्थं स्वीक्रियते स्वीक्रियते इत्यत्र वाक्यात् स्वीक्रियते इत्युक्ते अपेक्षावशेन स्वीकर्तव्यं का अत्र अपेक्षा इति मीमांसकानां पुनः प्रश्नः तिष्ठति तस्य समाधानम् उच्यते अपि च इत्यनेन अपि च विधिभिरेव इन्द्रादिदैवत्यानि हवींषि च चोदयद्भिः अपेक्षितम् इन्द्रादीनां स्वरूपम् अपेक्षा अस्ति इन्द्रादीनां किञ्चित् स्वरूपम् अपेक्षते एवञ्च विधिना अपेक्षित एव अर्थः अप्रद्वारीभूतः प्रतीयते तस्मात् सः स्वीकर्तुम् उचितः इत्युक्तं स्पष्टमुक्तं विधिभिरेव इन्द्रादिदैवत्यानि हवींषि चोदयद्भिः इन्द्रदेवताकं हविः विधीयन्ते खलु विधिभिः तैः इन्द्रादीनां स्वरूपम् अपेक्षितम् इन्द्रादीनां किञ्चित् स्वरूपम् अपेक्षते अन्यथा इन्द्रोद्देशेन हविः प्रदीयपदेत्वेन कथम् उच्यते इति न हि स्वरूपरहिता चेतस्य आरोपयितुं शक्यन्ते चेतस्य आरोपः अपेक्षते इन्द्रादीनां देवतोद्देशनं कर्तुं देवतानां मनसि आरोहः कर्तव्यः खलु देवताम् उद्दिश्य हविस्त्यक्तुं देवतायाः स्वरूपं मनसि स्थापनीयमस्ति तत्र किं प्रमाणं यस्यै देवतायै हविर्गृहीतं स्यात् तां ध्यायेत् वषट्करिष्यन् इति अस्ति यस्यै देवतायै हविर्गृहीतं स्यात् तां ध्यायेत् इत्यस्ति यागकाले तां ध्यायेत् इत्यस्ति तर्हि देवता ध्यानं कर्तव्यं हविषस्त्यागात् पूर्वं
तदर्थं देवतायाः ध्येयं स्वरूपं किञ्चित् अपेक्षते यदि स्वरूपं यदि नास्ति तर्हि तद् ध्यानं न सम्भवति इति कृत्वा विधिना अपेक्षितमेव इदं देवतास्वरूपम् इत्युच्यते एतदुपरि एकः प्रश्नः वस्तुगत्या अस्माभिः कर्तुं शक्यते शब्दस्यैव देवतास्वरूपत्वं शब्दस्य देवतात्वम् इति पक्षस्तु त्यक्तव्यः शब्दस्य देवतात्वेपि अर्थोपि सम्भवन् किमर्थम् उपेक्ष्यते अर्थस्तु अवश्यम् अपेक्षते अर्थ एव नास्ति इति अवश्यं न वक्तव्यम् अर्थाभावे प्रातिपदिकत्वं न स्यात् शब्दस्य अर्थस्तु अपेक्षते स च अर्थः कः इत्यपेक्षा अस्ति अर्थस्तु चेतनः यदा श्रुतिस्मृतिवाक्येभ्यः श्रूयते तर्हि चेतनः स्वीक्रियते अचेतनोश्चेत् अचेतनः इति भवतापि अङ्गीकृतं तस्य चेतनत्वं यत्र प्रतीयते तत्र सविग्रहा चेतना देवता सा अथवा निर्विग्रह इत्येव इदानीं विचारः यदा सविग्रहा चेतना देवता श्रूयते तर्हि तथैव अस्तु किमर्थं सः उपेक्ष्यते इति सविग्रहा एव देवता ध्यातुं शक्यते खलु सम्यक् ध्यातुं शक्यते केवलं शब्दस्वरूपध्यानापेक्षया सविग्रहा देवता यदा प्रतीयते सा सम्यक् चेतसि आरोहति इति कुतो न स्वीक्रियते ध्यानार्थं वस्तुगत्या स्वरूपं विनापि ध्यानं सम्भवति खलु इति प्रष्टुं शक्यते एतदुपरि अविद्यमानमपि ध्यायते इत्युक्ते अत्यन्त असतः ध्यानं न सम्भवति तर्हि किञ्चित् काल्पनिकं वा स्वरूपं तस्य अपेक्षते इति तु सर्वैरपि वक्तव्यम् अन्यथा ध्यातुं न शक्यते इति काल्पनिकं तत् स्वरूपम् उच्यमानं कल्पना च प्रातिभासिकी कल्पना व्यावहारिकी कल्पना इति पुनः चिन्तनीयं भवता किं क्रियते अर्थवादवाक्येभ्यः खलु इदम् उच्यते इति कृत्वा तत् अविद्यमानमेव इति प्रथमतो निश्चित्य ध्यानाय अपेक्षितं प्रातिभासिकं किञ्चित् स्वरूपं कल्पनीयं मीमांसकैः मया तु व्यावहारिकमेव स्वरूपं कल्प्यते मानान्तर अविरोधात् अर्थवादेन प्रतिपाद्यमानं स्वरूपं प्रातिभासिकं वा व्यावहारिकं वा इति कथं निर्णेतव्यं व्यावहारिकप्रमाणेन विरोधो नास्ति चेत् व्यावहारिकमिति निर्णेतव्यं व्यावहारिकप्रमाणेनापि विरोधो वर्तते चेत् तत् प्रातिभासिकमिति वक्तव्यं यथा यजमानप्रस्तरः इत्यत्र यजमानप्रस्तरयोरभेदः प्रातिभासिकः कुतः व्यावहारिकप्रमाणेन विरोधात् इन्द्रस्य वज्रहस्तत्वं तु व्यावहारिकेन केनापि प्रमाणेन विरुद्धं न तर्हि तद् व्यावहारिकमेव अस्तु इति कथने खलु औचित्यं भवति एतेन व्यावहारिकमेव किञ्चित् वज्रहस्तत्वं तस्य सिद्ध्यति इति मम निर्णयः तच्च विध्यपेक्षितं ध्यानं खलु कर्तव्यं ध्यानार्थं व्यावहारिकमेव स्वरूपं नापेक्षते खलु इति प्रथमतः एव निश्चित्य प्रतीयमानं स्वरूपं प्रातिभासिकमिति प्रकल्प्य प्रातिभासिकस्यापि ध्यानं सम्भवति इति कल्पनापेक्षया प्रतीयमानं तथैव स्वीकृत्य व्यावहारिकमेव तद्ध्यायताम् एवञ्च विध्यपेक्षितमेव खलु इदं कल्प्यते ध्यानं नाम अन्तःकरणवृत्तिः अन्तःकरणवृत्तेः अबाधितविषयकत्वम् उचितं बहुवारम् उक्तं तदपि कालत्रयाबाध्यविषयकत्वम् आदाय अन्तःकरणवृत्तेः सम्भवे तदेव तदभावे व्यावहारिकं तदभावे प्रातिभासिकमिति खलु क्रमः अयमेव न्यायः अत्रापि अनुसन्धेयः इदानीं यस्यै देवतायै इत्यादि वाक्येन देवतायाः ध्यानं कर्तव्यं तदर्थं च स्वरूपम् अपेक्षितमित्यागच्छति अपेक्षितमिति सर्वैरपि अङ्गीकृतं तत्र च व्यावहारिकं स्वरूपम् आदाय ध्यानसम्भवे तदेव कर्तव्यं न तु प्रातिभासिकम् तावदेव न च चेतस्यनारूढायै तस्यै देवतायै हविः प्रदातुं शक्यते श्रावयति च यस्यै देवतायै हविर्गृह्यते गृहीतं स्यात् तां ध्यायेत् वषट्करिष्यन् इति एवञ्च अस्य उत्तरम् आगतं विध्यपेक्षित एव अयमर्थः अर्थवादात् स्वीक्रियते न च शब्दमात्रम् अर्थस्वरूपं सम्भवति शब्दार्थयोर्भेदात् शब्दः एव ध्यायतां शब्द एव देवता इति पक्षस्य खण्डनम् अस्तु भोः शब्दः देवता भवतु शब्दमात्रं देवता इति न वक्तव्यं शब्दार्थयोर्भेदात् इति शब्द एव अर्थः इति न वक्तव्यं शब्दार्थयोर्भेदात् अर्थः अन्यः अपेक्षते इति शब्द एव ध्यातव्यः अर्थः इति भवता न वक्तव्यं शब्दस्य प्रातिपदिकत्वसम्पादनाय अन्यः अर्थः अपेक्षते शब्दानां स्वभिन्नार्थवाचकत्वनियमः अस्ति
स्वभिन्नार्थः अवश्यम् अपेक्षते शब्दस्य शब्दवाचकत्वमपि अस्ति इति ये वदन्ति तैरपि शब्दापेक्षया अन्यः कश्चन अर्थः अस्ति इति अवगन्तव्यम् इति लोके प्रसिद्धो न्यायः किमर्थं बाध्यते देवतावाचकशब्दानां विषये स्वं रूपं शब्दस्यातं नियतं शास्त्रे एवं तस्मिन् तद् अन्यः विषयः शब्दशास्त्रीयां संज्ञां विहाय अन्यत् स्वं रूपम् इति शब्दशास्त्रीया या संज्ञा सा अर्थपरा लोकप्रसिद्धाः ये शब्दाः व्याकरणशास्त्रनियमः भवति लोकप्रसिद्धाः अग्न्यादयशब्दाः यदा व्याकरणशास्त्रे सूत्रकारेण उपादीयन्ते तत्र शब्दस्वरूपम् उद्दिश्य खलु विधयः प्रवर्तन्ते इति शब्दस्वरूपस्यैव ढक् प्रत्ययकत्वं मध्वार्थस्य न च शब्दमात्रम् अर्थस्वरूपं सम्भवति शब्दार्थयोर्भेदात् तत्र यादृशं मन्त्रार्थवादयोः शब्दार्थयोर्भेदात् इत्यनेन इदमुक्तं शब्दस्वरूपमेव अर्थः इति न वक्तव्यम् अपि च अन्यः अर्थः अपेक्षते यत्र यादृशं मन्त्रार्थवादयोरिन्द्रादीनां स्वरूपम् अवगतं न तत् तादृशं शब्दप्रमाणकेन प्रत्याख्यातुं युक्तम् शब्दप्रमाणकेन पण्डितेन इत्यर्थः शब्दः प्रमाणं यस्य वयं शब्दप्रमाणकाः शब्दैकवेद्यम् अर्थं स्वीकुर्मः खलु अतः शब्दप्रमाणेन अवगतं स्वरूपम् अवगतं मन्त्रार्थवादयोः तर्हि एवम् इन्द्रादीनां यादृशं स्वरूपम् अवगतं मीमांसकं प्रति उच्यते भवानपि शब्दप्रमाणकः अहमपि एवं स्थिते भवता एव कल्पनागौरवं शब्देन प्रतीयमानं स्वरूपं मानान्तर अविरुद्धमपि तत् प्रथमतः प्रत्याख्याय अनन्तरं ध्यानार्थं तदेव स्वरूपं प्रातिभासिकम् अथवा काल्पनिकं प्रातिभासिकमिति तस्य शब्दो न भवति अस्माकं परिभाषया उच्यते काल्पनिकं किमपि स्वरूपं ध्यानाय परिकल्प्यते इत्युक्ते तवैव कल्पनागौरवम् इतिहासपुराणमपि व्याख्यातेन मार्गेण सम्भवन् मन्त्रार्थवादमूलत्वात् प्रभवति देवताविग्रहादि साधयितुम् इतिहासपुराणेषु उच्यते तत्सर्वं मूलप्रमाणम् अपेक्ष्य खलु प्रवर्तते स्वतन्त्रं प्रमाणं न भवति किल इति यत् पृष्टं तस्य समाधानं सत्यम् इतिहासपुराणानामपि इदानीम् उक्तरीत्या यदा वेदवाक्यमेव आदाय अस्माभिः देवताविग्रहः समर्थितः वेदे कुत्र अस्ति मन्त्रार्थवादयोः वर्तते तर्हि वैदिकमन्त्रार्थवादमूलकम् इतिहासपुराणादिकमिति वक्तव्यं वेदे ये मन्त्राः ये च अर्थवादाः तन्मूलकानि इतिहासपुराणानि तत्रत्याः कथाः पुनः इतोपि विस्तरेण अनेकथा शाखोपशाखाभिः प्रकल्प्य तत् धर्मोपदेशाय प्रवृत्तानि इति वक्तव्यं तर्हि तन्मूलकत्वमेव अस्यापि तत्र विग्रहादिकल्पनमस्ति चेत् तत्रापि अस्तु इतिहासपुराणबलादपि अस्तु प्रत्यक्षादिमूलमपि सम्भवति प्रत्यक्षादिमूलमपि सम्भवति लोकेपि प्रसिद्धिरस्ति इत्युक्तं खलु लोको नाम प्रत्यक्षं प्रत्यक्षादिमूलमपि सम्भवति इति तत् कथं भवति ह्यकस्मात् प्रत्यक्षमपि चिरन्तनानां प्रत्यक्षम् अस्माकम् अप्रत्यक्षमपि परन्तु प्रत्यक्षम् इत्युक्ते अस्माकं प्रत्यक्षं नास्ति खलु देवता विग्रहादिकं देवतायाः शरीरम् अस्माकं प्रत्यक्षं वा कथं तर्हि इत्युक्ते अस्माकं प्रत्यक्षं मास्तु चिरन्तनानां प्राचीनानां प्रत्यक्षं भवति पुराणेषु तथैव इति यद्यपि तत् प्रत्यक्षं वाक्यमुखेनैव अस्माकं ज्ञायते परन्तु प्रत्यक्षम् इत्येव ज्ञायते खलु वाक्यमपि व्यासादीनां ऋषीणां प्रत्यक्षदर्शनं दर्शयति तर्हि कस्यचित् प्रत्यक्षमस्ति प्रत्यक्षयोग्यत्वं ज्ञायते इति अर्थः प्रत्यक्षयोग्यत्वमस्ति तेषामपि अस्माकं सामर्थ्याभावात् तत् न भवति इत्येव भवति ह्यकस्मात् अस्माकम् अप्रत्यक्षमपि चिरन्तनानां प्रत्यक्षम् अस्माकं प्रत्यक्षं नास्ति इति कृत्वा चिरन्तनानामपि तत् प्रत्यक्षं न इति न मन्तव्यं भाष्यकारेण स्पष्टमुक्तं तथा च व्यासादयो देवादिभिः प्रत्यक्षं व्यवहरन्ति इति स्मर्यते कथासु वर्तते देवादिभिः सह प्रत्यक्षं व्यवहरन्ति इति ज्ञायते यस्तु ब्रूयाद् इदानीन्तनानामिव पूर्वेषामपि नास्ति देवादिभिर्व्यवहर्तुं सामर्थ्यम् इदानीन्तनानां सामर्थ्यं दृष्ट्वा पूर्वेषामपि तथा न भवति नास्ति इति यः
ब्रूयात् सः जगद्वैचित्र्यं प्रतिषेधे जगतः वैचित्र्यं सः नाङ्गीकरोति इत्यर्थः इदानीं जगत् यथा वर्तते तथैव सर्वकालेपि इति तु नास्ति खलु तदानीं यथा जगत् आसीत् इदानीं तथा नास्ति इदानीन्तनानां सामर्थ्यम् अन्यादृशमस्ति इदानीन्तनानां सामर्थ्यम् अन्यादृशमस्ति खलु तर्हि तदानीन्तनानामपि सामर्थ्यम् अन्यादृशमिति विषयस्तु भिन्नः तावदेव इदानीन्तनानां यादृशं सामर्थ्यं तत् तदानीन्तनैः ऊहितं वा न स्यात् कदाचित् ऊहितं स्यात् कदाचित् तर्हि मनुष्याणां सर्वदापि सामर्थ्यमस्ति तत् प्रकारान्तरेण प्रकटीभवति तावदेव प्राचीनास्तु देवताभिः सह व्यवहारं चक्रुः इदानीन्तनानां तन्न शक्यते दूरवाण्या सम्भवति व्यवहारे तत् क्रियते तावदेव परन्तु इदमपि सामर्थ्यम् अन्यादृशम् अतः जगद्वैचित्र्यं ये स्वीकुर्वन्ति तेषाम् अत्र किमपि आश्चर्यं नास्ति इदानीमिव च न अन्यदापि सार्वभौमः क्षत्रियोऽस्ति इति ब्रूयात् इदानीं सार्वभौमः कोऽपि क्षत्रियः अस्ति वा इदानीं नाम भगवत्पादानां काले नास्ति वा इदानीं सार्वभौमः क्षत्रियः कलियुगे एव नास्ति इति कृत्वा युगान्तरेपि सार्वभौमः कोऽपि क्षत्रियो नासीत् इति वक्तुं शक्यते एवम् अत एव राजसूयस्य अधिकारो नास्ति इदानीं कस्यापि सार्वभौमस्य क्षत्रियस्यैव राजसूये अधिकारः तस्मात् इदानीं सार्वभौमः कोऽपि क्षत्रियः अस्ति वा नास्ति तर्हि प्राचीनकालेपि नासीत् तस्मात् राजसूयादिविधयः अनर्थिकाः इति भवता वक्तुं शक्यते वा मीमांसकेन इति तदर्थमुच्यते ततश्च राजसूयादि चोदना उपरुन्ध्यात् सार्वभौमः क्षत्रियः तदानीं नासीत् इति कृत्वा इदानीन्तनं प्रपञ्चं दृष्ट्वा कदापि तदानीमपि नासीत् इति कल्पते राजसूयादीनाम् अधिकारी नास्ति इति यदि भवान् कल्पयेत् तर्हि राजसूयादिचोदनानाम् अप्रामाण्यमेव भवता कल्पितं स्यात् उपरुन्ध्यात् इत्युक्ते अप्रामाणिकं स्यात् बाधेत इत्यर्थः उपरुन्ध्यात् इदानीमिव च कालान्तरे अव्यवस्थितप्रायान् वर्णाश्रमधर्मान् प्रतिजानीत इदानीं यथा वर्णाश्रमधर्माः अव्यवस्थितप्रायाः वर्तन्ते इदानीं नाम भगवत्पादानामपि काले इति कृत्वा कालान्तरेपि सर्वकालेपि वर्णाश्रमधर्माः अव्यवस्थिताः एव इति वदेत् त्वयापि वक्तव्यं स्यात् एवं यदि वदेत् एवं ततश्च व्यवस्थाविधायि शास्त्रमनर्थकं स्यात् वर्णाश्रम आदि व्यवस्थाविधायि शास्त्रं तदपि अनर्थकं अप्रामाणिकं भविष्यति तस्मात् धर्मोत्कर्षवशात् चिरन्तनाः देवादिभिः प्रत्यक्षं व्यवजह्रुः इति श्लिष्यते अस्मदपेक्षया उत्कृष्टधर्मवन्तः ते योगजधर्मवन्तः ते प्रत्यक्षं व्यवजह्रुः देवादिभिः सह इति श्लिष्यते इति युक्ततरम् स्मरन्ति स्वाध्यायात् इष्टदेवता संप्रयोगः इत्यादि योगसूत्रम् स्वाध्यायात् इष्टदेवता संप्रयोगो भवति योगसूत्रेण सिद्धिरुक्ता विभूतिपादे स्वाध्यायः नाम विभूतिपादे नास्ति वा एवं स्वाध्यायस्य फलं तत्र यमनियमाः उक्ताः खलु स्वाध्यायः इत्यनेन मन्त्रजप नियमः स्वाध्यायस्य फलम् उक्तं मन्त्रजपः स्वीक्रियते स्वाध्यायस्य मन्त्रजपविशेषेण इष्टदेवता संप्रयोगः रूपं फलं भवति इत्युच्यते योगोऽप्यणिमाद्यैश्वर्यप्राप्तिफलः स्मर्यमाणः न शक्यते विभूतिपादे नास्ति विभूतयः अत्र नोक्ताः द्वितीयाध्याये वर्तते द्वितीयाध्याये अष्टानाम् अङ्गानां निरूपणं कृतम् एकैकस्य फलम् उच्यते अनन्तरम् एकैकस्य अङ्गस्य यमनियमादि अङ्गस्य कुत्र अन्तर्भवति स्वाध्यायः यमनियमादिषु नियमे अन्तर्भवति योगोऽप्यणिमाद्यैश्वर्यप्राप्तिफलः स्मर्यमाणः न शक्यते साहसमात्रेण प्रत्याख्यातुं शौच सन्तोष तपस्वाध्यायेश्वरप्रणिधानानि नियमाः इति स्मरणे नागतं प्रथमतः तत्र नियमेषु अन्तर्भवति तस्य फलं प्रतिपाद्यते तत् फलप्रतिपादकसूत्रमिदं स्वाध्यायात् इष्टदेवता संप्रयोगः इत्यादि स्मरन्ति योगोऽप्यणिमाद्यैश्वर्यप्राप्तिफलः स्मर्यमाणः न शक्यते साहसमात्रेण प्रत्याख्यातुम् एवं किमपि नास्ति इदानीन्तनानां
तद् अनुष्ठानपरम्परा नष्टा सामर्थ्यं नास्ति इति कृत्वा एतत् सर्वं व्यर्थमेव इति कल्पयितुं न शक्यते साहसमात्रं श्रुतिश्च योगमाहात्म्यं प्रख्यापयति पृथिव्यप्तेजोनिलखे समुत्थिते पञ्चात्मके योगगुणे प्रवृत्ते न तस्य रोगो न जरा न मृत्युः प्राप्तस्य योगाग्निमयं शरीरम् योगाग्निमयं शरीरं प्राप्तस्य श्वेताश्वतरोपनिषदि न रोगो न जरा न मृत्युः इत्येवं योगमाहात्म्यं प्रतिपादयति अयमेव अष्टाङ्गयोगः एव उच्यते एवमेव इति ऋषीणामपि मन्त्रब्राह्मणदर्शिनां सामर्थ्यं न अस्मदीयेन सामर्थ्येन उपमातुं युक्तम् मन्त्रब्राह्मणदर्शिनां सामर्थ्यम् अस्मदीयेन सामर्थ्येन न उपमातुं शक्यम् ऋषीणां तस्मात् समूलम् इतिहासपुराणं मन्त्रार्थवादमूलकम् इत्यर्थः लोकप्रसिद्धिरपि न सति सम्भवे निरालम्बना अध्यवसातुं युक्ता लोके प्रसिद्धिरपि सार्वजनीनप्रसिद्धिर्यदा भवति सति सम्भवे सा निरालम्बना इति न वक्तव्या ऐतिह्यप्रमाणम् इत्युच्यते खलु लोके वदन्ति चेदपि तत्र वदन्ति इत्युक्ते झटिति अप्रमाणम् इति न तद् युक्तं चेत् तदपि युक्तमित्येव स्वीकर्तव्यं मानान्तरबाधाभावे तस्माद् उपपन्नो मन्त्रादिभ्यः देवादीनां विग्रहवत्वाद्यवगमः ततश्च अर्थित्वादिसम्भवाद् उपपन्नो देवादीनामपि ब्रह्मविद्यायाम् अधिकारः दर्शनान्यप्येवमेव उपपद्यन्ते इदं किं विचारफलमुक्तम् अस्य अर्थः कः ज्ञायते वा दर्शनान्यपि एवमेव उपपद्यन्ते एवं स्वीकारे सत्येव क्रममुक्तिदर्शनानि उपपादयितुं शक्यन्ते उपासना अत्र विचारस्य फलमुच्यते देवानाम् अधिकारो वर्तते वा इति विचारेण अस्माकं कः उपयोगः देवानां ब्रह्मविद्यायाम् अधिकारः अस्तु वा मास्तु वा तव किं प्रयोजनं नाम मम प्रयोजनं किम् इत्येव वक्तव्यम् इत्युक्ते इदमेव प्रयोजनं क्रममुक्तिफलकानि उपासनानि क्रममुक्त्यर्थं यत्नः कर्तुं शक्यते नो चेत् क्रममुक्त्यर्थं किञ्चित् उपासनं कृत्वा लोकान्तरं गतस्य देवभावं प्राप्तस्य पुनः ब्रह्मविद्यायाम् अधिकारे एव नास्ति चेत् श्रवणमननादीनि अनुष्ठातुं पुनः इहलोके आगन्तव्यम् इति भविष्यति तर्हि क्रममुक्तिशास्त्रमेव बाधितं स्यात् क्रममुक्तिशास्त्रं किं वदति ततः एव अन्यस्य अर्थिनः कृते वक्तुं शक्यते खलु तत्र कृते न शक्यते किं मुमुक्षोः कृते क्रममुक्तिशास्त्रं मुमुक्षोः कृते खलु क्रममुक्तिं वदति इत्युक्ते अमुमुक्षोः कृते वा यः तत्र लोकान्तरं गतः सः तत्रैव श्रवणमननादिकम् अनुष्ठाय मोक्षं प्राप्स्यति इति खलु क्रममुक्तिशास्त्रस्य अभिप्रायः सः उपपादनीयश्चेत् तत्रैव लोकान्तरे देवभावं प्राप्तस्य श्रवणादिषु अधिकारो वर्णनीयः तच्च विग्रहवत्वादिकं विना न सम्भवति इति कृत्वा किं विवक्षितम् इत्युक्ते लोकान्तरप्राप्तिरेव फलं भवतु न लोकान्तरप्राप्तिमात्रं तु फलं न प्राप्तिमात्रम् अपि भवति परन्तु क्रममुक्तिफलकं तद् उपासनमिति यदा उच्यते तदा मुक्तिपर्यन्तं फलं वक्तव्यं तदर्थं सः श्रवणाद्यनुष्ठानाय पुनः इहलोके आगच्छेदिति न भवेत् खलु तथा आगन्तव्यमिति भविष्यति नियमो नास्ति नियम अवश्यं तत्रैव सः नियमो वर्तते किम् आगमनं विनैव मोक्षो भवति इति आगमनं इह कदाचिदेव खलु तथा न क्रममुक्तिफलकम् उपासनम् अनुष्ठाय यदि गतवान् तर्हि तत्रैव साक्षात्कारनियमो वर्तते साक्षात्कारश्च साक्षात्कारसामग्रीं विना न भवति सः यदि इहलोके श्रवणादिकं नानुष्ठितवान् तर्हि परलोके तेन श्रवणादिकम् अनुष्ठातव्यमेव चेत् तर्हि तत्र तदपेक्षितं विग्रहवत्वादिकं तस्य अस्ति इति समर्थनीयम् एवञ्च क्रममुक्तिशास्त्राणां प्रामाण्य अन्यथानुपपत्यापि इदं सिद्ध्यति इति एतेन अस्य विचारस्य फलं च दर्शितम् अस्माकमेव लोकान्तरं प्राप्तस्य तद् ब्रह्मलोकं प्राप्तस्य इत्यपि न इन्द्रलोकं प्राप्तस्यापि अधिकारो वर्णितः ब्रह्मलोकं प्राप्तस्य इत्येव न परन्तु इन्द्रलोकं प्राप्तस्य मुक्तिनियमो नास्ति इति कृत्वा तदत्र तुल्यरीत्या वक्तुं न शक्यते परन्तु विचारेण यदा लोकान्तरेपि अधिकारो वर्तते इति निर्णीयते तर्हि इन्द्रलोकं प्राप्तस्यापि
तत्र वैराग्यं सम्पन्नस्य दुःखदर्शनादिना वैराग्यं प्राप्तवैराग्यस्य श्रवणाद्यधिकारः सम्भवति इन्द्रलोकादेव मुक्तिरपि सम्भवति एवञ्च पुनः तेन इन्द्रलोकं प्राप्तुम् अत्र आगन्तव्यं स्यात् मोक्षं प्राप्तुम् अत्र आगन्तव्यम् इति नास्ति अयं विशेषः यतः कर्माधिकाराभावात् तत्र तमेव लोकं प्राप्तुं पुनः कदाचित् तत्र कर्माधिकारो नास्ति इति अत्र आगन्तव्यं स्यात् मोक्षं प्राप्तुं नागन्तव्यम् इति विचारफलम् अनेन निर्दिष्टं क्रममुक्तिदर्शनान्यपि एवमेव उपपद्यन्ते एवं चेदेव उपपद्यन्ते इति एतन्निधानोपत्या देवादीनां ब्रह्मविचारादिषु अधिकारः सिद्ध्यति। एवम् एकः अंशः केवलं वक्तव्यः अस्ति इदानीम् अर्थवादोक्तमपि विध्यपेक्षितं चेत् स्वीकर्तुं शक्यते इत्येव मीमांसकानामपि अभिप्रायः तदुक्त्वा एव इदानीं समर्थितम् एकः प्रश्नः अवशिष्टः अस्ति केवलं तात्पर्यं विना अर्थवादवाक्येभ्यः प्रतीयते इत्येतावन्मात्रेण यदि स्वीक्रियते तर्हि तात्पर्यं विनापि स्वीक्रियते इति आयाति तात्पर्यं विनापि विधेस्तु तत्र तात्पर्यं नास्ति तथापि तत् स्वीक्रियते इत्युच्यते चेत् कः दोषः वाक्यानां तात्पर्यवत्यर्थमादायैव प्रामाण्यम् इति व्यवस्था न स्यात् तात्पर्यवत्यर्थे एव वाक्यानां प्रामाण्यम् इति इयम् अवश्यापेक्षिता व्यवस्था न स्यात् इति तदुपरि वक्तव्यं मास्तु सा व्यवस्था किमर्थम् इति चेत् तदा वक्तव्यं यदि तात्पर्यवत्येव अर्थे प्रामाण्यम् इति न स्यात् तर्हि भोजनप्रकरणोच्चरितसैन्धवमानया इति वाक्यस्य अश्वानेन रूपे अर्थेपि प्रामाण्यं स्यात् अश्वानेनमपि ततः प्रतीयते कदाचित् इति कृत्वा प्रकरणम् अपर्यालोचयतः उद्बुद्ध अश्वविषयक शक्तिसंस्कारस्य पुरुषस्य अश्वानेन प्रतीतिः स्यात् सः अश्वानेनं कुर्वन् भवदुक्तमेव मया अनुष्ठितम् इति ब्रूयात् वदेत् प्रामाण्यं वारयितुं न शक्यते मम वाक्यस्य तत्र प्रामाण्यं नास्ति इति वक्तव्यं खलु अनेन वक्तुं न शक्यते तात्पर्यं नापेक्षते चेत् मम तत्र तात्पर्यं नास्ति अतः प्रामाण्यं नास्ति भवता अप्रामाणिकम् अनुष्ठितम् इति सः तर्जयितुं न शक्येत इति आपतति एवं तिष्ठति तस्मात् तात्पर्यवत्येव अर्थे प्रामाण्यं कल्पनीयम् इति न्यायः आदर्तव्यः इति चेत् तत्र किं वक्तव्यं यदि वा अवान्तरतात्पर्यम् अङ्गीक्रियते एव प्रयोजनवत्यर्थे विध्यपेक्षिते अर्थे अवान्तरतात्पर्यं स्वीक्रियते एव भोजनप्रकरणोच्चरिते सैन्धवमानया इति वाक्ये अश्वानेने अवान्तरतात्पर्यमपि नास्ति प्रकृत अनुपयोगित्वात् प्रकरणविरुद्धत्वात् इति अवान्तरतात्पर्यप्रकल्पनपूर्वकं विवरणाचार्याणाम् उपपादनरीतिः भामतीकाररीत्या किं वक्तव्यम् इत्युक्ते तैः अवान्तरतात्पर्यमिति नोक्तं भाष्यकारैरपि नोक्तं प्रतीयते स्वीक्रियते इत्येव उक्तं तर्हि पूर्वोक्तदोषः तिष्ठति खलु इति प्रश्नः तस्य समाधानं वक्तव्यं न्यायरक्षामणौ उक्तं मानान्तरेण अनधिगतं मानान्तरेण अबाधितं विद्युपयोगी च किञ्चित् मन्त्रार्थवादवाक्येभ्यः प्रतीयते तत्र तत् स्वीक्रियते इति खलु तत्र प्रतीयते इत्यस्य नियमेन प्रतीयते अर्थवादः इति देवताधिकरणन्यायः यदा उच्यते मन्त्रः अर्थवादः इत्यपि न वक्तव्यं यस्मात् कस्माश्चिदपि वाक्यात् अन्यार्थतात्पर्यकात् वाक्यात् अन्यार्थतात्पर्यकात् वाक्यमात्रात् वाक्यात् इत्येव अन्यार्थतात्पर्यकात् वाक्यात् मानान्तरेण अविरुद्धं मानान्तरेण अप्राप्तं च यत्किञ्चित् प्रतीयते नियमेन प्रतीयते तत् नियमेन प्रतीयते तद् गृह्यते इति नियमेन प्रतीयते इति विशेषणं योजनीयम् इदानीं किं भवति सैन्धवमानया इति भोजनप्रकरणोच्चरितात् वाक्यात् नियमेन अश्वानेन न प्रतीयते
कस्यचित् प्रकरणादिपर्यालोचनरहितस्य भ्रान्तिवशात् तथा प्रतीयते इत्येव कदाचिदेव प्रतीयते नियमेन प्रतीयते वा नियमेन प्रतीयते वा भोजनप्रकरणोच्चरितात् अश्वमानया इति सैन्धवमानया इति वाक्यात् अश्वानेन नियमेन प्रतीयते वा न प्रतीयते प्रकरणं पर्यालोचयतः अवश्यं न प्रतीयते प्रायेण प्रकरणपर्यालोचनं कुर्वन्तः एव खलु वाक्यार्थबोधं प्राप्नुवन्ति तस्मात् कदाचिदेव तथा प्रतीयते अत्र तु किं जातं मन्त्रार्थवादवाक्येभ्यः प्रथमतः देवताविग्रहादिविषयकः शाब्दबोधः नियमेन जायते नियमेन तत्र एतादृश अर्थः प्रतीयते तस्मात् नियमेन प्रतीयमानः सः अर्थश्चेत् तत्र तात्पर्यं विनापि प्रामाण्यस्वीकारेण बाधो नास्ति इत्युक्त्वा दीक्षितेन्द्रैः भामतीकारमतं समर्थितम् अस्तु तावत् पर्याप्तम् सिद्धान्तदेशसङ्ग्रहेऽपि द्वितीयपरिच्छेदे रेवतीवाक्यमादाय अयं विषयः चिन्तितः तत्र भामतीमतमेव अनूदितम् उक्तं परन्तु अस्मिन् विषये भामती मतमेव अनूदितम् तत्र रेवतीवाक्यस्य यागविधाने तात्पर्यं रेवत्यधिकरणकवारवन्तीयसाम्नः प्रतिपादने तात्पर्यं नास्ति तथापि अयं लोकतः सिद्धः अर्थो न वारवन्तीयसाम्नः रेवत्यधिकरणकत्वं लोकतः सिद्धं न लोकतः विरुद्धमपि न प्रतीयते च तत् स्वीक्रियते इत्युक्तम् ओम शन्नो मित्रः शन्वर्णः शन्नो भवत्तर् इमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुः नमो